आत्मन प्रतिकूलानि परेषां न समाचरेत् एतत् अवलम्ब्य अहं किञ्चित् वदामि। एतत् धर्मस्य सोपानं परपीडा पापमेव। तर्हि यदि वयम् अन्ये जनानां कृते प्रतिकूलम् आचरणं न कुर्मः चेत् शान्तं स्नेहपूर्णं च वातावरणं करोमि भवति। किञ्चित् जनस्य मनोविकारः विकृतम् अस्ति, तत्तु न्यूनम् एव। अतः वयं सर्वेषां कृते यदि समीचीनं व्यवहारं करिष्यति तर्हि अस्माकं पुण्यं वर्धिष्यति। अस्तु।